ನಮಸ್ಕಾರ ವೆಲ್ಕಮ್ ಬ್ಯಾಕ್ ಟು ಮೈ ಚಾನಲ್ ಈ ವಿಡಿಯೋದಲ್ಲಿ ವಿಷ್ಣು ಸಹಸ್ರನಾಮದ ಯಾವ ಶ್ಲೋಕಗಳನ್ನು ಯಾವ ನಕ್ಷತ್ರದವರು ಹೇಳಿಕೊಳ್ಳಬೇಕೆಂದು ತಿಳಿಸುತ್ತೇನೆ ಮೃಗಶಿರ ನಕ್ಷತ್ರದವರು ಹೇಳಿಕೊಳ್ಳಬೇಕಾದ ಶ್ಲೋಕ ಒಂದನೇ ಪಾದ ಉಪೇಂದ್ರೋ ವಾಮನ ಪ್ರಾಂಶುರ ಅಮೋಘ ಶುಚಿರೋರ್ಜಿತ ಅತೀಂದ್ರ ಸಂಗ್ರಹ ಸರ್ಗೋ ಧೃತಾತ್ಮ ನಿಯಮೋ ಯಮಃ उपेन्द्रो वामनः प्रांशुरमो घर्षुचिरोर्जितः अतीन्द्रः संग्रहः सर्गो धृतात्मानियमो यमः उपेन्द्रो वामनः प्रांशुरमो अतीन्द्रः संग्रहः सर्गो धृतात्मानियमो यमः उपेन्द्रो वामनप्रांशुरमो घर्षुचिरोर्जितः अतीन्द्रः संग्रहः सर्गो धृतात्मानियमो यमः उपेन्द्रो वामनप्रांशुरमो घर्षुचिरोर्जितः अतीन्द्रः संग्रहः सर्गो धृतात्मानियमो यमः उपेन्द्रो वामनप्रांशूरमो घर्षुचिरोर्जितः अतीन्द्रः संग्रहः सर्गो धृतात्मानिपेन्द्रो वामनप्रांशूरमोघुचिरोर्जितः अतीन्द्रः संग्रहः सर्गो धृतात्मानियमो यमः उपेन्द्रो वामनप्रांशुरमो घैचिरोर्जितः अतीन्द्रः संग्रहः सर्गो धृतात्मानिन्द्रो वामनप्रांशुरमोघैषुचिरोर्जितः अतीन्द्रः संग्रहः सर्गो धृतात्मानियमो यमः ಉಪೇಂದ್ರೋ ವಾಮನ ಪ್ರಾಂಶುರ موಘ ಶುಚಿರೂರ್ಜಿತಃ ಅತೀಂದ್ರಃ ಸಂಗ್ರಹ ಸರ್ಗೋ ದೃತಾತ್ಮಾನ ನಿಯಮೋಯಮಃ ಉಪೇಂದ್ರೋ ವಾಮನ ಪ್ರಾಂಶುರ موಘ ಶುಚಿರೂರ್ಜಿತಃ ಅತೀಂದ್ರಃ ಸಂಗ್ರಹ ಸರ್ಗೋ ದೃತಾತ್ಮಾನ ನಿಯಮೋಯಮಃ ಮೃಗಶಿರ ನಕ್ಷತ್ರ ಎರಡನೇ ಪದದವರು ಹೇಳಿಕೊಳ್ಳಬೇಕಾದ ಶ್ಲೋಕ वेद्यो वैद्यसदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः वेद्यो वैद्यसदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः वेद्यो वैद्यसदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः वेद्यो पेद्यो वैद्यसदायोगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः वेद्यो वैद्यसदायोगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः वेद्यो वैद्यसदायोगी वीरः माधवो मधुः अतीन्द्रियो महामायुः महोत्साहो महाबलः वेद्यो वैद्यसदायोगी वीरः माधवो मधुः अतीन्द्रियो महामायु महोत्साहो महाबलः वेद्यो वैद्यसदायोगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः पेद्यो वैद्यसदायोगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः वेद्यो वैद्यसदायोगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः वेद्यो वैद्यसदायोगी वीरहाधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः मृगशिर नक्षत्र मूरने पादव श्लोक महाबुद्धिर् महावीर्यो महाशक्तिर् महाद्युतिः अनिर्देश्य वपुश्रीमान् अमी आत्मा महादृद्रु महाबुद्धिर् महावीर्यो महाशक्तिर् महाद्युतिः अनिर्देश्य वपुश्रीमान् अमी आत्मा महादृदृक् महाबुद्धिमर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुश्रीमान् अमी आत्मा महादृदृक् महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुश्रीमान् अमी आत्मा महादृदृक् महाबुद्धिर्महावीर्योक्तिर्महाद्युतिः वपुश्रीमान् अमीत्मादृक् महाबुद्धिर्महावीर्योक्तिर्महाद्युतिः अनिर्देश्य वप्श्रीमान् अमीत्मा महादृदृक् महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुश्रीमान् अमी आत्मा महादृदृक् महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुश्रीमान् अमी आत्मा महादृदृक् महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुश्रीमान् अमी आत्मा महादृदृक् ಮಹಾಬುದ್ಧಿರ್ಮಹಾವೀರ್ಯೋ ಮಹಾಶಕ್ತಿರ್ಮಹಾದ್ಯುತಿ ಅನಿರ್ದೇಶ್ಯ ವಪು ಶ್ರೀಮಾನ್ ಅಮೇ ಆತ್ಮ ಮಹಾದ್ರಿ ದೃಕ್ ಮಹಾಬುದ್ಧಿರ್ ಮಹಾವೀರ್ಯೋ ಮಹಾಶಕ್ತಿರ್ ಮಹಾದ್ಯುತಿ ಅನಿರ್ದೇಶ್ಯ ವಪುಶ್ರೀಮಾನ್ ಅಮೇ ಆತ್ಮ ಮಹಾದ್ರಿ ದೃಕ್ ಮೃಗಶಿರ ನಕ್ಷತ್ರದವರು ನಾಲ್ಕನೇ ಪಾದದವರು ಹೇಳಿಕೊಳ್ಳಬೇಕಾದ ಶ್ಲೋಕ ीभर्ता श्रीनिवासतां गतिः अनिरुद्धरानन्दो गोविन्दोतिः महेश्वासो महीभर्ता श्रीनिवासस्सतां गतिः अनिरुद्धरानन्दो गोविन्दो गोविदां पतिः महेश्वासो महीभर्ता श्रीनिवासस्सतां गतिः अनिरुद्धसुरानन्दो गोविन्दो गोविदां पतिः महेश्वासो महीभर्ता श्रीनिवासस्सतां गतिः अनिरुद्ध सुरानन्दो गोविन्दो गोविदां पतिः महेश्वासो महीभर्ता श्रीनिवासस्सतां गतिः अनिरुद्ध सुरानन्दो गोविन्दो गोविदां पतिः महेश्वासो महीभर्ता श्रीनिवासस्सतां गतिः अनिरुद्ध सुरानन्दो गोविन्दो गोविदां पतिः महेश्वासो महीभर्ता श्रीनिवासस्सतां गतिः अनिरुद्धरानन्दो गोविन्दो गोविदां पतिः महेश्वासो महीभर्ता श्रीनिवासस्सतां गतिः अनिरुद्धसुरानन्दो गोविन्दो गोविदां पतिः महेश्वासो महीभर्ता श्रीनिवासस्सतां गतिः अनिरुद्धसुरानन्दो गोविन्दो गोविदां पतिः महेश्वासो महीभर्ता श्रीनिवासस्सतां गतिः अनिरुद्धसुरानन्दो गोविन्दो गोविदां पतिः ಮಹೇಶ್ವಾಸೋ ಮಹೀಭರ್ತ ಶ್ರೀನಿವಾಸ ಸತಾಂಗತಿ ಅನಿರುದ್ಧ ಸುರಾನಂದೋ ಗೋವಿಂದೋ ಗೋವಿದಾಂಪತಿ ಈ ವಿಡಿಯೋ ನಿಮಗೆ ಇಷ್ಟವಾಗಿದ್ದಲ್ಲಿ ಲೈಕ್ ಶೇರ್ ಕಮೆಂಟ್ ಹಾಗೂ ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡುವುದನ್ನು ಮರೆಯಬೇಡಿ ಧನ್ಯವಾದಗಳು